ಮುಂದೆ अनोपधालोपिनोऽन्यतरस्याम् अन्नन्तात् बहुरीहेः उपधालोपिनः ङीप् वा स्यात्। ङीप् भवति चेत् बहुराज्ञी, ङीप् न भवति चेत् किं बहुराजन् इति अस्ति खलु। वृन्नेभ्यो ङीप् प्राप्तः अनो बहुरीहेः अन्नन्तात् बहुरीहेः न ङीप्, ङीप् न भवति चेत् टाप् अपि न भवति। कुतः? अदन्तत्वं नास्ति। अतः ङीप् न भवति इति पक्षे आदौ पश्यामः। बहु राजन् सु उपदा दीर्घः बहु राजान् सु सुलोपः न लोपः बहु राजा बहु राजानो बहु राजानः स्त्रीलिङ्गे। तदनन्तरं ततः अग्रे सूत्रमस्ति खलु डाबुबाभ्याम् अन्यतरस्य सूत्रद्वयोपात्ताभ्याम्। इदानीम् अस्माभिः ङीप् निषेधः केन कृतः? अनो बहुरीहेः इति सूत्रेण कृतः। तदपि डाबुबाभ्याम् इत्यत्र उपात्तमस्ति सूत्रद्वयं खलु। मनः अनो बहुरीहेः। अतः इदानीं किं जातं? विकल्पेन डाब् भवति। डाब् भवति चेत् बहुराजन् टेः तिलोपः बहुराज बहुराजा बहुराजे बहुराजा बहुराजे बहुराजाः। रमाशब्दः कति रूपाणि? बहुराज्ञी बहुराज्ञौ बहुराज्ञः बहुराजा बहुराजानो बहुराजानः बहुराजा बहुराजे बहुराजाः। अग्रे द्विवचने अस्ति बहुराज्ञी एकवचनं बहुराज्ञौ द्विवचनं गौर्यौ। जातं वा? एतत् प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः विशिष्टं सूत्रम्। इतः परं प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः न यासयोः उदीचाम् आतस्थाने एकपूर्वायाः भस्त्रेषाजाज्ञाद्वा स्मानिः पूर्वाणामपि इति सूत्रचतुष्टयं हेडक् सूत्रमस्ति। अवगतम्? एतद् अवगम्यते चेत् अग्रे अवगम्यते। एतद्द्वयम् अवगतं चेत् ततः अग्रे। तत्त्रयं तेन सह सर्वादीनि सर्वनामानि सूत्रमस्ति खलु। तदवगतं चेत् चतुर्थं सूत्रम् अवगम्यते। प्रत्ययस्थात् कात् पूर्वस्य इत् आपि असुपः इति पदच्छेदः। षट्पदात्मकं सूत्रम्। प्रत्ययस्था पंचमी विभक्ति एकवचनं, कात् इत्यपि पंचमी विभक्ति एकवचनं, पूर्वस्य षष्ठी, इत् विधीयमान प्रथमा विभक्ति एकवचनं, रस्वः विधीयते प्रत्ययस्थात् कात् खलु। सम्यक् एव उक्तं। प्रत्ययस्थात् पंचमी कात् पंचमी पूर्वस्य आत् पूर्वस्य आतः आतः इति वक्तव्यम्। आत्मा पूर्वस्यात इदाप्यसुपः इति खलु सूत्रम्। आतः आत इत्यत्र विसर्गः न श्रूयते। क्व गतः विसर्गः? प्रत्ययस्थात् कात् पूर्वस्यातः इदाप्यसुपः। तत् पुस्तके नास्ति विसर्गः, किन्तु मया पदच्छेदः क्रियते। प्रत्ययस्थात् कात् पूर्वस्य आतः इत् आपि असुपः। सप्तपदं सूत्रं, पूर्वं षट् इति उक्तम्। आतः विसर्गः क्व गतः पुस्तके? किं सूत्रम्? लोपश्याकल्यस्य। अवगतम्? आत सु आतर् आतै आत खलु। लोपशास्त्रस्य सिद्धत्वात् न स्वरसन्धिः, पुनः गुणसन्धिः न भवति।
प्रत्ययस्थात् कात् पूर्वस्यात् इत्यत्र पूर्वस्यातेत् इति न भवति। पुनः पुनः एतन्न कथ्यते। एकवारं मया पाठितं चेत् मनसि सर्वदा धर्तव्यम्। अवगतं? हाँ। किं जातम्? आतः इति षष्ठी विभक्ति एकवचनं तपरकरणं कृतं, नाम आकारस्य इत्यर्थः। इत् प्रथमा विभक्ति एकवचनम्। अत्र इत् नाम एति गच्छति इति इत् न, अत्र इत् इति इकारस्य तपरकरणं कृतं, ह्रस्व इकारः इत्यर्थः। आपि इति आपित्यस्य सप्तमी विभक्ति एकवचनम्, आपि आपि परे इत्यर्थः। न सुप् असुप् अथवा न अविद्यमानः सुप् असुप्, तस्य असुपः। अवगतं? प्रत्यये तिष्ठति इति प्रत्ययस्थः, तस्मात् प्रत्ययस्थात्। कात् चिन्ता नास्ति। पूर्वस्य आतः इत् आपि असुपः, न सुप् असुप् तस्मात् असुप्, तस्य असुपः। चिन्ता नास्ति अन्यत्र कुत्रापि। एवञ्च सूत्रार्थः प्रत्ययस्थात् ककारात् पूर्वस्य, प्रत्ययस्थात् ककारात् पूर्वस्य यः आतः अकारः तस्य इकारः आदेशः स्यात् आपि परे, सः आप सुपः परो न चेत् इति उदाहरणे स्पष्टं भविष्यति। सर्व इति अस्ति, सर्व इति सर्वे जानन्ति, सर्व इति शब्दः अस्ति इति भवन्तः जानन्ति। भवन्तः नाम अत्र पुल्लिङ्गे भवति इति कृत्वा भवन्तः इति जानन्ति। किं जातं? सर्व, तस्य टापि किं भवति? सर्व खलु। सर्व इति शब्दः अस्ति अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति एकं सूत्रमस्ति, अस्ति वा? अव्ययसर्वनाम्नाम् अकच् प्राक्तेः। सर्वनाम, सर्वशब्दस्य सर्वनामसंज्ञा अस्ति खलु। सर्व इति स्त्रीलिङ्गे अस्ति, तत्र टी आ खलु। अतः आकारात् प्राक् अकच् इति कश्चन प्रत्ययः। अवगतं? सर्वा इति अस्ति खलु, तत्र टी आ, आकारात् पूर्वम् अकच् भवति। अव्ययसर्वनाम्नाम् अकच् प्राक्तेः, तेः प्राक् अकच् भवति। एवञ्च सर्व अक् आ, सर्वका इति जातम्। ज्ञायते? पश्यतु अत्र प्रत्ययस्थात् ककारात्, अयं प्रत्ययः ककारो वा? ककारः प्रत्ययः, अकच् प्रत्ययः खलु। अकच् तद्धितं प्रत्ययः। प्रत्ययस्थात् ककारात् पूर्वस्य, सर्वका इत्यत्र प्रत्ययस्थः ककारः अस्ति, तादृशककारात् पूर्वस्य कः अस्ति? कः अस्ति? मया इतोपि कश्चन दोषः कृतः, तत्र आतः इति न अतः इति। प्रत्ययस्थात् कात् पूर्वस्यातः इति अस्ति खलु, पूर्वस्य अतः इति ह्रस्वाकारः सवर्णदीर्घः अस्ति, तत् एकं मया कृतः दोषः। प्रत्ययस्थात् ककारात् पूर्व, तत् पश्यन्तु, सर्वका इति अस्ति, प्रत्ययः ककारः अस्ति, प्रत्ययस्थात् ककारात् पूर्वस्य कः अस्ति? पूर्वः। सर्वका इत्यत्र ककारः प्रत्ययश्चेत् प्रत्ययात् पूर्वे कः अस्ति? अकारः अस्ति खलु। प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य अस्ति खलु, अतः अकारस्य इत् स्यात्, इकारः स्यात्, इकारः स्यात्। आपि परे, आपि परे आप अस्ति खलु, सर्वका इति अस्ति, सर्वका आपि परे, सः आप
सुपः परेण चेत् सः आप सर्वका इत्यत्र यः आकारः वर्तते सः सः स आप सुपः परो न चेत् सः आपः परे सुप् नास्ति सः आप सुपः परे नास्ति खलु सुप् अस्माभिः पूर्वं न कृतमेव सर्वा इति प्रातिपदिकात् अकच् कृतः सु प्रत्ययः न कृतः एव अवगतम् अतः सर्वका इत्यत्र वकारोत्तरवर्ति अकारस्य इकारे सर्विका सर्विका सु इदानीं सु प्रत्ययः विधीयते ಏನು हलङ्यादिना सर्विका पुनरेकवारं कथनीयं किं सर्व स्त्रीत्वविवक्षायां टाप् सर्वः सुप् न कृतः सर्वनाम संज्ञा वर्तते सर्वाशब्दस्य अतः अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इत्यनेन टेः प्रागकच् अत्र टी वर्तते अचोन्त्यादि टी आकारः तस्मात् प्राक् अकच् इत्यत्र चकारस्य हलन्त्यम् अक्क ककारोत्तरवर्त्यकारस्य उपदेशयोजनास्य अक् इति भवति सर्व अक् आ सर्वका प्रत्ययस्थात् ककारः प्रत्ययस्थात् ककारात् पूर्वस्य सर्व अकारः अस्ति खलु अकारस्य इकारः स्यात् आपि परे अस्ति खलु आप ककारात् परे सर्वका आप अस्ति सः आप सुप् परे नास्ति चेत् सुप् नास्ति अतः इत्वे सर्विका एवमेव कारिका डुक्रीकरणे इति कश्चन धातुः वर्तते तस्मात् नुल् त्रचौ इति सूत्रेण नुल् प्रत्ययः विधीयते कृ न्वल् अनुबन्धलोपे कृ वो युवोरनाकौ इति एकं सूत्रमस्ति तत्र वो इति अस्ति खलु वो इत्यस्य अक इति आदेशः भवति कृ अक कृ इत्यत्र वृद्धिः कार अक कारक अवगतं कारक इति रूपं सिद्धं स्त्रीत्वविवक्षायां टाप् पुल्लिङ्गे तु कारकः स्त्रियां कारक इत्यस्ति अजाद्यतष्टाप् अयमदन्तः अतः टाप् किं कारका इति जातम् इदानीं पश्य प्रत्ययस्थात् प्रत्ययः कः नुल् नाम अक इति आदेशः कृतः खलु अक इति प्रत्ययः प्रत्ययस्थात् ककारात् अस्ति वा प्रत्ययस्थः ककारः अस्ति प्रत्ययस्थात् ककारात् पूर्वस्य कः अस्ति पूर्वः अकारः अस्ति प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् अस्ति खलु इकारः स्यात् आपि परे अस्ति वा आप परे कारका अस्ति खलु आपि परे सः आप सुपः परो न चेत् सः आप सुप् परे नास्ति सुप् नास्ति एव अतः कारिका इदानीं विशिष्टात् प्रातिपदिकसंज्ञायां सुपुत्पत्तौ हलङ्यादिना स्वरूपः कारिका अवगतम् अवगतं पठतु प्रत्ययस्थात् पूर्वस्यात् इदाप्य सुपः प्रत्ययस्थात् ककारात् पूर्वस्याकारास्यादापि करे स सुपः परो न चेत् अग्रे कारिका अतः किं नौका अतः किं नौका दलकृत्यं नाम सूत्रे विद्यमानानां पदानां प्रयोजनं दलकृत्यमिति कथ्यते पृच्छते इदानीम् अतः किं कः अभिप्रायः सूत्रे प्रत्ययस्थात् कात् पूर्वस्यातः इत्यत्र अतः इति नास्ति चेत् का हानिः इति प्रश्नः अतः इति नास्ति चेत् सूत्रस्वरूपं किं भवति प्रत्ययस्थात् कात् पूर्वस्य इत् आप्य सुपः कः अर्थः प्रत्ययस्थात् ककारात् पूर्वस्य
अकारस्य इति नास्ति इदानीं प्रत्ययस्थात् ककारात् पूर्वस्य इकारः स्यात् यः कोऽपि भवतु अ भवतु ओ भवतु किमपि वा भवतु इकारः स्यात् आपि परे स आप् सुपः परो न चेत् नौ इति शब्दः वर्तते औकारान्त स्त्रीलिङ्ग नौ इति शब्दः नौः नावो नावः तस्मात् स्वार्थे क इति प्रत्ययः अवगतं नौ क स्त्रीत्वविवक्षायाम् अजातिकष्टात् नौका इदानीम् अतः इति नास्ति सूत्रे सूत्रार्थः अत्र योजनीयः प्रत्ययस्थात् ककारः प्रत्ययः प्रत्ययस्थात् ककारात् पूर्वस्य इकारः स्यात् कः अस्ति औकारः अस्ति तस्य इदानीम् इकारः प्राप्नोति निका इति स्यात् नौका इत्यस्य स्थाने अतः किं वक्तव्यं तत् अग्रेपि वक्तव्यं प्रत्ययस्थात् ककारात् पूर्वस्य इकारः स्यात् आपि परे आपस्ति नौका आपस्ति आपि परे सा आप सुपः परो न चेत् सुप् परे नास्ति खलु अतः किम् अत्र दोषः अतः अतः इति वक्तव्यम् अतः इति उच्यते चेत् अत्र नास्ति अत्र औकारः अस्ति खलु नौका इत्येव न तु निका अतः किं नौका अग्रे प्रत्ययस्थात् किं शक्नोति इति शका प्रत्ययस्थात् किं प्रत्ययस्थात् इति सूत्रे नास्ति सूत्रस्वरूपं किं भवति कात् पूर्वस्य इदाप्यसुपः कात् पूर्वस्यातः इदाप्यसुपः कः अर्थः ककारात् पूर्वस्य अकारस्य इकारः स्यात् आपि परे सः आप् सुपः परो न चेत् शकलदृशक्तौ इति धातु शक्नोति इति भवति तस्मात् नन्दिग्रहिपचादिभ्यो लृणिञ्यचः इति सूत्रेण किम् अच् प्रत्ययः शक इति जातः खलु शक् इति धातुः शक टाप् प्रत्ययः शका इति जातः किं शका अत्र पश्यतु ककारात् पूर्वस्य अस्ति वा ककारः अस्ति ककारात् पूर्वस्य अकारस्य अस्ति वा अकारः अस्ति तस्य इकारः स्यात् अस्ति खलु इकारः शकारोत्तरवृत्ति तस्य इकारः स्यात् आपि परे अस्ति वा आप् अस्ति टाप् अस्ति शका सः आप् सुपः परे नास्ति सुप् न कृतः अतः अत्रापि शिका इति स्यात् अतः किं वक्तव्यं प्रत्ययस्थात् इति वक्तव्यं प्रत्ययस्थात् इति उच्यते चेत् अयं ककारः प्रत्ययस्थः न कुत्रत्यः धातुस्थः खलु शक् अत एव शक्नोति इति तत्र शक्नोति इति शका अवगतं धातौ अस्ति तद्वारणाय प्रत्ययस्थात् इति वक्तव्यम् अग्रे सुपः असुपः किम् अंतिर्वेद असुपः किं बहुपरिव्राजका नगरी बहुपरिव्राजका नगरी अत्र पश्यतु परिव्राजक इति अस्ति खलु परि इति उपसर्गपूर्वक व्रजगतौ इति धातोः नुल् प्रत्ययः यथा कारकः इति रूपं साधितम् अस्माभिः कृ धातोः नुल् प्रत्ययः तद्वत् परिव्राजकः व्रज नुल् व्रज अका व्राज अका व्राजकः परिव्राजकः संन्यासी इत्यर्थः अवगतं बहवः परिव्राजकाः यस्यां नगर्यां सन्ति सा नगरी उच्यते बहुपरिव्राजका नगरी इति बहवः बहुजस् परिव्राजका जस् अनेकमन्यपदार्थे सुपोधातु प्रातिपदिकयोः अत्र पश्यतु बहु जस् कृतं परिव्राजका जस् इति कृतम् अत्रैव अस्ति अग्रे विशेषः ज्ञायते पूर्वं जस् कृतम् अतः बहु इति पदं परिव्राजक इति पदं जातम् इदानीं सुपोधातु प्रातिपदिकयोः इति सुब्लुके ज्ञायते इदानीं किं नास्ति असूपः इति नास्ति सूत्रस्वरूपं किं
प्रत्ययस्थात् का पूर्वस्य इदापि टाप् कृतः बहुपरिव्राजक का इति जातम्। प्रत्ययस्थात् परिव्राजक इत्यत्र प्रत्ययस्थः ककारः खलु नुल् आदेशः प्रत्ययस्थात् ककारात् पूर्वस्य परिव्राजक जकारोत्तरवर्ती अकारस्य तद् वक्तव्यं। जकारोत्तरवर्ती अकारस्य प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात्। आपि परे अस्ति वा आप सः आप सुपः परे अस्ति अत्र कथं सुपः परे अस्ति अत एव उक्तं खलु बहवः परिव्राजकाः बहुजस् परिव्राजकः जस् इति समासः सुपो धातु इति इदानीं प्रत्ययलोपे प्रत्ययलक्षणमानयतु सुपस्ति खलु तत्र सुपः परे अस्ति टापत् अत एव बहवः परिव्राजकाः इत्यत्र परिव्राजकः इति स्त्रीलिङ्गेन पुल्लिङ्गे अस्ति स्त्रीलिङ्गे चेत् सुपः प्रागेव टाप् भवति अतः बहु परिव्राजकः इति समासानन्तरं रूपं संसाध्य ततः टाप् वक्तव्यं बहुपरिव्राजक टाप् बहुपरिव्राजका इति इदानीं जातम् अत्र यः आ इति अस्ति सः सुपः परे अस्ति सुप् अस्ति मध्ये सुपो धातु इति प्रेषितः खलु सः सुप् अस्ति अत्र अतः अत्रापि स्यात् इदानीम् असुपः इति न उच्यते चेत् अतः असुपः इति वक्तव्यम् असुपः इति उच्यते चेत् किं भवति सुप् परे अस्ति खलु अतः इत्थं न बहुपरिव्राजका नगरी इत्येव अवगम्यते अत्र स्थगयामः मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।